श्री प्रत्यंगिरा कवचं 1 सर्वार्थ साधनं देवी उवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रपारग देव्याः प्रत्याङ्गिरायाञ्च कवचं यत्प्रकाशितं सर्वार्थसाधनं नाम कथयस्व मयि प्रभो। भैरव उवाच शृणु देवी प्रवक्ष्यामि कवचं परमाद्भुतं सर्वार्थसाधनं नाम त्रैलोक्ये चातिदुर्लभं सर्वसिद्धिमयं देवी सर्व ऐश्वर्यप्रदायकं पठान्नाचान्वनान् मर्त्यश्रै त्रैलोक्य ऐश्वर्य भाग् भवेत्। सर्वार्थसाधकस्यास्य कवचस्य ऋषिः शिवः छन्दो विराट् पराशक्तिर्जगद्धात्री च देवता धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः न्यासः। श्रीसर्वार्थसाधककवचस्य शिवऋषये नमः शिरसि विराट् छन्दसे नमः मुखे श्रीमत्प्रत्यङ्गिरा देवतायै नमः हृदये ऐं बीजाय नमः गुह्ये ह्रीं शक्तये नमः पादौ श्रीकीलकाय नमः नाभौ धर्मार्थकाममोक्षेषु विनियोगाय नमः सर्वाङ्गे कवचं। प्रणवं मे शिरः पातु वाग्भवं च ललाटकं ह्रीं पातु दक्षनेत्रं मे लक्ष्मीर्वामसुरेश्वरी प्रत्यङ्गिरा दक्षकर्णं वामे कामेश्वरी तथा लक्ष्मीः प्राणं सदा पातु वदनं पातु केशवः गौरी दुरसनां पातु कण्ठं पातु महेश्वरः स्कन्ददेशं रति पातु भुजौ तु मकरध्वजः शङ्खनिधिः करो पातु वक्षः पद्मनिधिस्तथा ब्राह्मी मध्यं सदा पातु नाभिं पातु महेश्वरी कौमारी पृष्ठदेशं तु गुह्यं रक्षतु वैष्णवी वाराही च कटिं पातु चैन्द्री पातु पदद्वयं भार्यां रक्षतु चामुण्डा लक्ष्मी रक्षतु पुत्रकान् इन्द्रः पूर्वे सदा पातु आग्नेयामग्रिदेवता यां यमः सदा पातु नैऋत्यां निरृतिस्तथा पश्चिमे वारुणः पातु वायव्यां वायुदेवता सौम्यां सोमः सदा पातु चैशान्यामीश्वरे विमुः ऊर्ध्वं प्रजापतिः पातु यदश्चानन्तदेवता राजद्वारे श्मशाने तु अरण्ये प्रान्तरे तथा जले स्थले चान्तरिक्षे शत्रूणां निवहे तथा एताभिः सहिता देवी चतुर्बीजा महेश्वरी प्रत्यङ्गिरा महाशक्ति सर्वत्र मां सदावतु। फलश्रुतिः इति ते कथितं देवी सारात्सारं परात्परं सर्वार्थसाधनं नाम कवचं परमाद्भुतम् अस्यापि पठनात् सद्यः कुबेरोऽपि धनेश्वरः इन्द्रद्याः सकला देवाः धाराणात् पठनाद्यतः सर्वसिद्धीश्वराः सन्तः सर्व ऐश्वर्यम् आप्नुयुः पुष्पाञ्जलयुष्टकं दत्त्वा मूलेनैव सुकृत् पठेत् संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात् प्रीतिमन्येयन्तः कृत्वा कमला निश्चला गृहे वाणी च निवसेद्वक्त्रे सत्यं सत्यं न संशयः यो धारयति पुण्यात्मा सर्वार्थसाधनाभिधं कवचं परमं पुण्यं सोऽपि पुण्यवतां परः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्यविजयी भवेत्। पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा बहु पुत्रवती भयात् वन्ध्यापि लभते सुतं ब्रह्मास्त्रादीनि शास्त्राणि नैव कृन्तन्ति तत्तनुम् एतत् कवचम् अज्ञात्वा यो जपेत् परमेश्वरीं दारिद्र्यं परमं प्राप्य सोचिरान् मृत्युम् आप्नुयात् इति श्रीरुद्रयामाल मन्त्रे पञ्चाङ्गकण्ठे सर्वार्थसाधनं नाम श्री प्रत्यङ्गिरा कवचम्।